प्रिय प्रेक्षकाः नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। कर्नाटकराज्ये बेङ्गलूर नगरे वर्धितगतागतस्य सम्मर्दस्य पश्चात्तले गतागतं समीचीनरीत्या आविष्कर्तुं रथ्यायाः उभयतः अन्यायेन वर्तमानानां वीधि विक्रेतॄणां नयरूपीकरणार्थं पद्धतिं प्रख्याप्य कर्नाटक गृहमन्त्री श्री डी.के. शिवकुमार महोदयः विज्ञानसभाङ्गाः इतर रक्षपुरुष नेतारः व्यापारसङ्घानां च कृतमुखामुखसङ्गमे एव सः ईदृशं निर्णयम् अकरोत्। वीधि वाणिज्य प्रोत्साहनार्थं 60,000 वीधि व्यापारिणः पञ्जीकरणं कृत्वा तेषाम् आवश्यक साहाय्यानि आचरिष्यन्ति इति च सः न्यवेदयत्। वाहनानां यानस्थानविषये कश्चन नियन्त्रणं पालयेत्। तद्देशस्थापनानां साहाय्येन वाहनयानस्थानविषये सञ्जातसमस्याः परिहरिष्यन्ति च। युद्धपश्चात्तले होर्मुस् जलमार्गे स्थगिते सति वस्तुगमनानि अत्यन्तं सङ्कीर्णरीत्या एव प्रचलन्ति। तत्परिहारार्थं सौदी UAE राष्ट्रे नूतनरथ्या विकासयितुं निश्चिक्यतुः। समुद्रभूमिद्वारा गतागतं विकास्य एव वस्तूनां गमनपद्धतिः आविष्कुर्वन्ति। सौदी राष्ट्र दमां देशात् UAE राष्ट्र शार्जा राज्यं प्रति एव रथ्यायाः विभावना। सममेव भारतराष्ट्रे पाचकवातकस्य वर्धित क्षामपरिहारार्थम् इरान् राष्ट्रस्य समर्थनपश्चात्तले द्वे महानौके होर्मुस् जलमार्गद्वारा आगच्छतः जग्वसन्त् वैन्ग्यास् इति द्वे महानौके एव प्रस्थिते स्तः। धन्यवादः।